Sunada Veda Sangha, and this was formed in Connecticut with 3 families in the year 2013. Today, they have 10 families in the group, and they chant over the weekends on regular basis. Today, we are missing few of their members. Veda team members today here are Pashupati Bangalore, Sundaresh Panavara, Keshav Kumar, Natraj Gosavi, and Chandra Bhatt. Thank you for coming. Can you come, please? All of you please meditate on your Ishta Devata, Kula Devata. Om Namo Brahma Vidya Sampradayakatprabhyaha. Om Namo Vamsharishibhyaha. Shri Gurubhyo Namaha Hari Om. Shri Gurubhyo Namaha Hari Om. Shri Gurubhyo Namaha Hari Om. Om Gananam Ganapatikam Havamahe Kavim Kavinam Upamashravastvam Kesharajam Brahmanam Brahmanaspata Anashunvanno Divesvita Sadhanam Mahaganapataye Namaha Prano Devi Saraswati Vadevirvahini Dhinama Vitravatu Ano Divo Brahata Parvatada Saraswati Yajata Kantu Yajnam Vādevai Namaha Om Shanno Mitra Shamvaruna Shanno Bhavatvaryama Shanna Indro Brahaspatihi Shanno Vishnurukramaha Namo Brahmane Namaste Vayo Tvameva Pratyaksham Brahmasi Tvameva Pratyaksham Brahma Vadishyami Rutam Vadishyami Satyam Vadishyami Tanmamavatu Tadvattaramavatu Avatu Mam Avatu Bhaktaram Om Shanti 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 Om Sahana Bhavatu Sahanau Bhunaktu Sahaviryam Karavavahai Tejasvinavaditamastu Ma Vidvishavahai Om Shanti Shanti Shanti. We'll be chanting Ganesha Atharvana shortly. Om Bhadram Karne Vishnuryama Devaah Bhadram Pashyemakshaviryajatraah Sthirairangai Sushtuvaram Sastanuni Vyashema Devahitam Yadayu Swasti na Indro Vruddhashravah Swasti na Pusha Vishwavedah Swasti nastaksho arishthanemihi Swasti no Brahaspatir Dadatu Om Shanti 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 Om Namaste Ganapataye Tvameva Pratyaksham Tattvamasi Tvameva Kevalam Dattasi Tvameva Kevalam Dattasi Tvameva Kevalam Bhattasi Tvameva Sarvam Kalvidam Brahmasi Tvam Sakshadatmasi Nityam Rutam Vachmi Satyam Vachmi Avatmamam Avavaktaram Avashotaram Avadhataram Avadhataram Avanujanam Avashishyam Avapashchatat Avapurastat Avottaratat Avadakshinatat Avachutatat
सर्वतोक्षोत्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयः त्वं चिन्मयः त्वमानन्दमयः त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो यो नवः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो गणादीं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारपरतरः अर्धेन्दुलसितं तारेण शुद्धम् एतत्तमनुस्वरूपम् गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारस्यान्त्यरूपम् बिन्दुरुत्तररूपम् नादसञ्जानम् संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निश्चुद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं प्रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं पूर्वकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः पूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सुष्ठुः प्रकृतेः पुरुषात्परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते लम्बोदराय सगन्धाय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः सुष्ठुवादं सुस्तनूभिः यशेमदेवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति न साक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः Next one we will be chanting is Purusha Sukta. तच्चयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु वेदकं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो भूत्वा अद्यतिष्ठदशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यं पुरामृतस्वस्ते
त्रिपादस्यामृतं दिवि त्रिपादोद्भवै पुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वं व्यक्रामत् आचरानशने अभि तस्मात् विराटरायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चात् भूमिमतो गुणः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीराज्यम् ग्रीष्मशरद्रविः सप्तास्यासन्परिधयः त्रिसप्तसविदः कृताः देवा यज्ञं तन्वानाः अबध्नं पुरुषं वशं तद्यज्ञं वर्णिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्तः साध्या ऋषयश्च ये तस्मात् यज्ञात् सर्वभूतः संवृतं वृषदाज्यं पशुगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्मात् यज्ञात् सर्वभूतः ऋचः सामानि जज्ञिरे चन्दागुंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त येनेतो वयागतः गावो हजज्ञिरे तस्मात् जाता अजावयः यत्पुरुषं यददुः कतिदा व्यकल्पयन् मुखं किमस्य गौबाहु बाहुरूपादारुचेते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः पूरोदकस्य यद्वैश्यः पद्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुसूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्यामासीदन्तरिक्षं शीर्ष्णोऽद्यो समवर्तत पद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकानुकल्पयन् वेदामेतं पुरुषं महान्तम् आदित्यवर्णं तपसस्वपाले सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा शिवलं यदास्ते राजा पुरस्ताद्यवराजहार चक्रक्षविद्वान् प्रतिशतसहस्रः तमेवं विद्वान् अमृतैः भवति नान्यं पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि कर्माणि प्रथमानि आसन् एहनाकं महिमानस्य चन्ते यत्र पूर्वे साध्या सन्ति देवाः अद्य सम्भूतः पृथिव्यैरसाः च विश्वकर्मणः समवर्ततानि तस्य त्वष्टावितररूपमेति तत्पुरुषस्य विश्वमाजानमग्रे एतावमेतं पुरुषं महान्तम् आदित्यवर्णं तपसः परस्तात् अग्निं विद्वान् अमृतैः भवति नान्यं पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिम् मरीचीनां पदविच्छन्ति वेदसः यो देवेभ्यः आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मणे रुचं ब्राह्मणं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा संप्रचेः श्रीश्वरे लक्ष्मीश पत्न्योः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् विचित्रं महिषाणा अमं महिषाणा सर्वं महिषाणा ॐ तत्संयो साधुनीमहे गातुं यज्ञाय गातुं यज्ञपतये
विश्वं नारायणं देवमक्षरं परमं पदं विश्वतत्परमानित्यं विश्वं नारायणं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यास्मे स्वर्गं शाश्वतं शिवमच्युतं नारायणं महात्मेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्मतत्त्वं नारायणः परः नारायणपरो ज्ञाता ज्ञानं नारायणः परः यच्च किञ्चित् तत्सर्वं दृश्यते श्रूयते वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं समिदं समुद्रेन्दं विश्वशम्भुवं पद्मकोशप्रतीकाशकं हृदयं चाप्यतोमुखम् अधो निश्चापितस्यान्ते नान्यामुपरि तिष्ठति द्वारपाशाकुलं भाति विश्वस्यायतनं महत् सन्ततकं शिलाभिस्तुतं पत्याघोषसन्निभं तस्यान्ते सुशिरं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वाच्यर्विश्वतोमुखः सोग्रगुग्निभजन्तिश्चन्नाहारमजरः कविः शीलपूर्वमदस्यायैरश्मयस्तस्य सन्ततः सन्तापयति समं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणियोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था विद्युल्लेखेव भास्वरः नीवारशूकवद्गन्वी पीताभास्वर्यरूपमा तस्यां शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिस्वेन्द्रस्तोऽक्षरः परमस्वराट् हृदयं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ शान्ति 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 We'll be chanting Medha Sutta next. We feel that is very auspicious for all the learners, all of us, not just the music learners, everybody. And after we chant this, we will try to give you things that Medha Sutta is asking us to contemplate. Hari Om मेधा देवी दुषमाणा नागाः विश्वाधिपतत्रा सुमनस्य माना त्वया दुष्टानुगमाना दुरुक्ताः बृहत्पदे मविदरे सुविराः त्वया दुष्टऋषिर्भवति देवि त्वया ब्रह्मागतश्रीनुतत्वया त्वया दुष्टश्चित्रं विन्दते वसुसानो दुषस्य कविनो न मेधे मेधामहिन्द्रो ददातु मेधां देवी सरस्वती मेधां मे अश्विना बुभावा दत्तां पुष्करस्रजा अप्सरासु च या मेधा गन्धर्वेषु च यन्मनः दैवी मेधा सरस्वती सा मां मेधा सुरभिर्जुषतासु आमां मेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगती च गम्या ऊर्जस्वती पयसा बिम्बमाना सा मां मेधा सुप्रतीका दुषन्तां मयि मयि प्रजां मयि श्रेयो ददातु मयि मेधां मयि प्रजां मयीन्द्रियं ददातु मयि मेधां मयि प्रजां मयि सूर्यो राजो ददातु
प्रचोदयात् So, Veda Sutta, well, first of all, on behalf of the group, that we call ourselves the Veda group, I would like to thank you all for ಹೇಳಿಸ್ತಾ ಇಲ್ವಾ? ಈಗ ನಾವು ಚಾಟ್ ಮಾಡ್ತಿದ್ದೇನೆ ಕೇಳಿಸ್ತಿಲ್ಲ. So, Namaste, Shri Guru Namaha. On behalf of this group, I would like to thank you all, particularly Jitendra, Kishore and team, for the opportunity to share some of these ancient hymns with you all. We feel blessed to be part of having this opportunity. Swami Vivekananda has said, music is divine, and those who understand it are truly blessed. And we feel blessed to be among those who really understand music and practice it. As with any task, you start with some intention. For example, earlier chants we did, Bhadram Karnebi Shriyama Deva. We want to hear good things, Bhadram, great things with our ears. Bhadram Pashyema. Let us see auspicious things, good things with our eyes. And hear auspicious things, maybe be the spiritual content with strong limbs, maybe serve our passive with lifespan allotted to by the Devas. These are some of the messages in the early sloka we did. Then I'm going to switch over to the suttas. Suttas are really su-uktam iti suttam, that which is properly revealed or well said. It's pretty short. There are several hundreds of suttas. They are short and sweet. Today we did Purusha Sutta, Narayana Sutta, Medha Sutta, and I think after this we'll conclude Shri Sutta. So the Medha Shakti, I don't know if there is a big English word, but it has many different knowledges that are revealed in this Medha Sutta. Manana Shakti, Shravana Shakti. Manana, you hear, then you have to internalize that. That knowledge, that intellect, that is power to contemplate, that is Medha Shakti. And then, for example, you have to read some conclusions. So that Shakti is also Medha Shakti. There is a story, there was a Brahmin, and a cow enters his garden and starts eating all kinds of stuff there. He had a stick and he was trying to figure out how to get that out of there. He's not a knowledge about the cows and he wasn't sure where he should push it out. A walker by comes and he sees his problem, he picks up the stick and just gives a big scare to the cow and it runs away. So the conclusions are acting upon that, that what we sometimes call street smartness or whatever, but it also Medha Shakti. And then of course there is Maya, power of Brahma, the power of God. All of that, trying to understand that is also Medha Shakti. So this is praise of the Medha Shakti, the intuitive prayer, and there is all forms of intelligence expressed in this. For example, in the beginning, we say, Vishwachi Bhadra Sumanasya Mana. Sumanas. So Manasasachare, Chamatkar said, having peaceful mind, the Devi Vishwachi, the entire universe, bless us with that. And then also we talk about Ashwino Bhava Dattam Pushkarasvaja. Ashwino's brothers, they're wearing lotus garland, the Pushkarasvaja. And they are believed to be the doctors. One is a physician, one is a surgeon, that time bless us with knowledge on how to maintain our health. And this covers the gambit of various intellect and knowledge we need to have.
So that is what we contemplate on. And it is believed that if students and learners, if they meditate or chant this every day, also learning some of the meaning behind that, they will be blessed with that. Baby shark. नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् आदिवे च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः. So we'll close with the mantra pushpa. Hare Om. योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्निरायतनं वेद आयतनवान् भवति आवो वा अग्निरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति असैवैतपन्नपामायतनम् आयतनवान् भवति यो मुष्यकपद आयतनं वेद आयतनवान् भवति आपो वा अमुष्यकपद आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद
कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः वेदान्तोक्तो वेदान्ते प्रतिष्ठितः तस्य प्रतिनिधिः तस्य परमश्वरः